ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् 15 पाठे तत्र आदौ तावत् कर्मप्रवचनीययुक्ते द्वितीया इत्यत्र पर्जन्यो जपमनुप्रावर्षतु इति यत् उदाहरणं दृष्टं तस्य अर्थः यः उक्तः हेतुभूतजपोपलक्षितं वर्षणम् इत्यर्थः। मूले इत्यस्य अस्माभिः व्याख्यायां चर्चा कृता, विस्तरेण अत्र विमर्शः कृतः। ततः तत्र परापि हेतौ तृतीया अनेन बाध्यते। अत्र हेतौ तृतीया विभक्तिः प्राप्ता भवति। सा तृतीया विभक्तिः एतेन नाम कर्मप्रवचनीययुक्ते द्वितीया विभक्तिविधानेन बाध्यते इति पठितम्। तदनन्तरं लक्षणेत्थम्भूताख्यानभागवीप्सासु प्रतिपर्येण वाह इत्यादिना सिद्धे पुनः संज्ञाविधानसामर्थ्यात्, नाम पुनः संज्ञाविधानसामर्थ्यात् तत्र परापि हेतौ तृतीया विभक्तिः एतेन सूत्रेण बाध्यते इति उक्तम्। ततः अग्रे सूत्रम् अस्माभिः पठितं तृतीयार्थे इति। तस्य अर्थः दृष्टः। अस्मिन् द्योत्ये अणुः उक्तसंज्ञः स्यात्। अस्मिन् अर्थे द्योत्ये अणु इत्येतस्य कर्मप्रवचनीयसंज्ञा भवति इति। ततः नदीम् अन्ववसिता सेना इति तत्र उदाहरणं दृष्टं। सहयुक्ते प्रधाने इति तृतीयार्थः अत्र विवक्षितः भवति इति तत्र उदाहरणेन अत्र ज्ञातं, व्याख्यायां च अयं विषयः प्रतिपादितः। अतः ततश्च तत्र ष्ञ्यबन्धनं नाम अवसिता इत्यत्र ष्ञ्यबन्धने इति धातुः भवति। तस्मात् क्तप्रत्ययेन अव उपसर्गपूर्वकतया इदं रूपं सिद्धं भवति इति पठितम्। ततः हीने इति अग्रिमं सूत्रमस्माभिः पठितं। हीने द्योत्ये अनुःप्राग्वत् इति। एवं खलु तत्र हीने अर्थात् न्यूनार्थे अर्थात् निकर्षार्थे द्योत्ये, निकर्षे द्योत्ये अनु इत्येतस्य कर्मप्रवचनीयसंज्ञा भवति। तत्र अनुहरिन्सुराः इति उदाहरणं पठितं। हरेः हीनाः इति तस्य अर्थः च दृष्टः। ततः उपोधिके च इति अग्रिमं सूत्रं पठितम्। अधिके हीने च द्योत्ये उप इति अव्ययं प्राक् संज्ञं स्यात् इति पठितम्। अधिके सप्तमी वक्ष्यते, नाम अधिकार्थे अत्र सप्तमी विभक्तिः अस्माभिः वक्ष्यते इति उक्तम्। तत्तु अग्रे, नाम यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी इति सप्तमी प्रकरणे एव सूत्रमिदं पठिष्यते इति उक्तम्। अत्र तु हीनार्थे उदाहरणं भवति उपहरिन्सुराः इति। अर्थः सः एव, नाम हरेः हीनाः सुराः इति। तदनन्तरं लक्षणेत्थम्भूताख्यानभागवीप्सासु प्रतिपर्यणवः इति अग्रिमं सूत्रम् अस्माभिः आरब्धं पठितम्। तत्र लक्षणम् अपि च इत्थम्भूताख्यानं भागः वीप्सा इति चत्वारः अर्थाः उक्ताः। अतः सूत्रार्थः उक्तः। येषु अर्थेषु विषयभूतेषु
प्रत्यादयः उक्तसंज्ञाः स्युः। नाम प्रत्यादयः प्रति परि अनु एते त्रयः अत्र वर्तन्ते। एते उक्तसंज्ञाः भवन्ति, अर्थात् कर्मप्रवचनीयसंज्ञकाः भवन्ति इति तत्र उक्तम्। तत्र उदाहरणस्य ईषदेव आरम्भः अस्माभिः कृतः। नाम प्रथमः अर्थः यः अत्र उक्तः लक्षणार्थः, तस्मिन् लक्षणार्थे किम् उदाहरणं भवति, तस्य उदाहरणस्य अत्र ईषदिव पठनमात्रम् अस्माभिः कृतं। वृक्षं प्रति परि अनु वा विद्योतते विद्युत् इति अस्माभिः तत्र दृष्टम्। तत्र अग्रे पठनात् पूर्वं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः काः आसन् इति एकवारं पठामः। पुनश्च संस्मरणमिव भवति। पठिष्यमाणेन विषयेण सह अन्तःसम्बन्धः अपि उपस्थापितः भवति। तत्र उक्तं व्याख्यायां लक्षणेत्थं भूत लक्षणं ज्ञापकम् अयं प्रकार इत्थं तं प्राप्तः इत्थं भूतः तस्याख्यानम् उपपादकम् इत्थं भूताख्यानं भागः स्वीकार्योंशः तत्स्वामी विवक्षितः व्याप्तुं कार्त्स्न्येन सम्बन्धुम् इच्छा वीप्सा लक्षणं च इत्थं भूताख्यानं च भागश्च वीप्सा च इति द्वन्द्वात् विषयसप्तमी तदाह एष्विति एष्वर्थेषु द्योत्येषु इति तु नाश्रितं व्याप्तुम् इच्छायास्तद्योत्यार्थत्वाभावादिति भावः लक्षण इति उदाहरणं वक्ष्यते इति शेषः वृक्षं प्रतीति वृक्षं प्रतिपरि अनु वा विद्योतते विद्युत् इति च उदाहरणम् अस्माभिः तत्र दृष्टम्। तत्र वृक्षं प्रति नाम वृक्षं चिह्नीकृत्य विद्युत् विद्योतते एवं खलु। तत्र कथयिष्यते व्याख्यातः अग्रे कथयिष्यते अत्र अर्थपूर्वकं विवरणं करिष्यते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं च कारकप्रकरणस्य अस्माकं क्रमे 15 पाठाः गतपाठाः सम्पन्नः। अधुना तावत् कारकप्रकरणस्य 16 पाठः अस्माकं क्रमे तत्र आरब्धो भवति। तत्र 16 अस्मिन् पाठे अग्रे व्याख्याम् अनुसरामः। वृक्षं प्रतीति एतदनन्तरं कथयति लक्ष्यलक्षणभावसम्बन्धो द्वितीयार्थः इति। लक्ष्यलक्षणभावसम्बन्धः द्वितीयार्थः अत्र वर्तते इत्युक्तं। नाम द्वितीयाविभक्तेः अयमर्थः अत्र वर्तते। यतोहि पूर्वमुक्तं खलु लक्ष्यलक्षणभावसम्बन्धे द्योत्ये लक्षण इति शब्दस्य अर्थविशेषः उक्तः। तत्र लक्ष्यते ज्ञायते अनेन इति लक्षणम् इत्युक्तं खलु। अतः लक्ष्यलक्षणभावसम्बन्धः द्वितीयार्थः इति। तर्हि लक्ष्यभूतः कः एवं खलु। लक्षणभूतश्च कः नाम लक्ष्यः ज्ञाप्यः लक्षणः ज्ञापकः अथवा लक्षणं ज्ञापकं लक्ष्यं ज्ञाप्यम् एवं खलु। तत्र अग्रे किं कथयति इति आदौ पश्यामः। स च नाम लक्ष्यलक्षणभावसम्बन्धः द्वितीयार्थः अत्र वर्तते इति यदुच्यमानं वर्तते। तत्र कथयति स च प्रत्यादिद्योत्यः नाम एतादृशः द्वितीयार्थः यः लक्ष्यलक्षणभावसम्बन्धः वर्तते सः प्रत्यादिद्योत्यः नाम प्रतिपरि अनु एते ये त्रयः वर्तन्ते एतैः क्रमशः तत्तदुदाहरणे द्योत्यते इति भावः।
कथयति वृक्षेण लक्ष्यमाणा विद्युत् द्योत्यते इत्यर्थः। तर्हि लक्ष्यभूता विद्युत् वर्तते, लक्षणभूतः वृक्षः वर्तते, ज्ञापकः वर्तते इति भावः। वृक्षेण लक्ष्यमाणा विद्युत् द्योत्यते इत्यर्थः। कथं? यथा रात्रौ तडित् पतति खलु, तडित् पतति इति वयं कथं जानीमः? कश्चन शब्दः भवति, सत्यं। ततः परं तस्याः दर्शनमपि भवति खलु, परन्तु दर्शनं कथं भवति? एकं तु साक्षात् आकाशं यदि पश्यामः तदा दर्शनं भवति, परन्तु यदा तडित् पतन्ती भवति अथवा विद्युत् पतन्ती भवति तत्समये एव वयम् आकाशमपि पश्यन्तः भवामः इति तु न भवति खलु। अस्माकं दृष्टिः कदाचित् गेहे भवति वा, अथवा कस्मिंश्चित् वस्तुविशेषे भवति वा, अथवा कदाचित् वृक्षे भवति वा। विद्युतः पतनेन वृक्षः अवलोकितः भवति, तेन वयं जानीमः ओह् विद्युत् विद्योतते। द्युत इति नाम प्रकाशते इति भावः, नाम विद्युतः प्रकाशः भवति इति भावः। अतः वृक्षः तत्र लक्षणभूतः, विद्युत् तत्र लक्ष्यभूता वर्तते इति। अपि च प्रथमः लक्षणार्थः यः उक्तः वर्तते लक्षणेद्धं भूताख्यान इत्यादिसूत्रे, तद्विषये वयम् अत्र पठन्तः स्मः इत्यपि बुद्धौ स्थापनीयम्। सम्यक् अग्रे कथयति उत्पन्नविनष्टा विद्युत्। उत्पन्ना पुनः विनष्टा, एवं खलु। उत्पन्ना च एषा विनष्टा च उत्पन्नविनष्टा का विद्युत्। कथयति तदुत्पादितः वृक्षप्रकाशोऽपि, एवं खलु। विद्युता वृक्षप्रकाशोऽपि उत्पादनं, नाम वृक्षस्य प्रकाशः जातः, नाम वृक्षः तत्र दृष्टिपथं गतः इति भावः। तदुत्पादितः वृक्षप्रकाशोऽपि उत्पन्नविनष्ट एव। वृक्षस्य यः प्रकाशः अस्ति अन्धकारे, वस्तुतः वृक्षसकाशात् प्रकाशः न भवति, परन्तु वृक्षस्य प्रकाशः नाम वृक्षस्य दर्शनम् इति अर्थः अत्र ग्राह्यः। वृक्षप्रकाशः यः वर्तते सः अपि उत्पन्नविनष्ट एव। यदा विद्युत् पतिता तदा एव वृक्षस्य दर्शनमपि अभूत्, यदा विद्युत् नास्ति तदा वृक्षस्य दर्शनमपि न जायते अन्धकारकारणात्, एवं खलु। कथयति उत्पन्नविनष्ट एव। कथयति तथा च वृक्षप्रकाशोत्तरं विद्युतः असत्त्वेन प्रत्यक्षाभावात् अनुमेया सा एवं खलु। नाम वृक्षप्रकाशोत्तरं नाम वृक्षस्य प्रकाशनं यदा जातं भवति, अस्माभिः तद् दृश्यते ईषद् विद्युतः पतनकारणात्। अतः वृक्षप्रकाशोत्तरं विद्युतः असत्त्वेन, विद्युत् या वर्तते तस्याः असत्त्वेन वा न वा, विद्युत् तत्र न तिष्ठति। प्रत्यक्षाभावात् अनुमेया, नाम अनुमेया सा, नाम प्रत्यक्षरूपेण नास्ति सा विद्युत्, परन्तु अनुमेया विद्युत् पतिता। कथयति ततश्च प्रकाशितेन वृक्षेण विद्युज्ञानात् वृक्षो लक्षणम् इत्युक्तं खलु पूर्वं। वृक्षः लक्षणं भवति, विद्युत् अत्र लक्ष्यं भवति, एवं खलु। अतः लक्ष्यलक्षणभावसम्बन्धः अत्र कश्चन वर्तते, स एव अत्र द्वितीयायाः अर्थः वर्तते। यश्च अर्थः, या च द्वितीया वृक्षम् इत्यत्र उच्यते। अतः क्रमशः त्रीणि उदाहरणानि खलु अत्र भवन्ति। वृक्षं प्रति विद्योतते विद्युत्, वृक्षं परि विद्योतते विद्युत्, वृक्षम् अनुविद्योतते विद्युत्, एवं खलु। इति सर्वत्रापि वृक्षेण लक्ष्यमाणा विद्युत् विद्योतते इति अर्थः सर्वत्रापि अत्र ग्राह्यः, एवं खलु। इति अस्ति कश्चन विशेषः। इति प्रथमः लक्षणार्थः यः अत्र उक्तः वर्तते, तत्सम्बद्धानि उदाहरणानि अस्माभिः अत्र पठितानि। समीचीनम्। अधुना द्वितीयः अर्थः तावत् सूत्रे यः उक्तः तत्सम्बद्धानि उदाहरणानि द्रष्टव्यानि वर्तन्ते, एवं खलु। अतः तत्र उच्यते इत्थं भूताख्यान इति इत्यस्ति। तत्र
मूले उक्तं खलु इत्थं भूताख्याने अस्मिन् अर्थे व्याख्याता कथयति उदाहरणं वक्ष्यते इति शेषः नाम इत्थं भूताख्यानार्थे अधुना उदाहरणं वक्ष्यते इति अग्रे कथयति भक्तो विष्णुं प्रतीति मूले उदाहरणमस्ति खलु भक्तः विष्णुं प्रतिपरि अनुवा इति तर्हि एकवारमत्र इत्थं भूताख्यान इत्यस्य अर्थमपि स्मरामः किमुक्तं पूर्वं पश्यन्तु अयं प्रकारः इत्थं तं प्राप्तः इत्थं भूतः तस्याख्यानम् उपपादकम् इत्थं भूताख्यानम् एवं खलु एवं वर्तते विषयः वा न वा तर्हि किम् उदाहरणं भक्तः विष्णुं प्रति नाम यः भक्तः वर्तते नाम विष्णोः भक्तः वर्तते इति सामान्येन अर्थः अत्र अवगम्यते व्याख्याता कथयति पश्यन्तु भजसेवायां भक्तिः अस्य अस्ति इति भक्तः मत्वर्थीयः अर्ष आद्यच अर्ष आदिभ्यो च इत्यनेन सूत्रेण मत्वर्थे अत् प्रत्ययः भवति अच् अच् इति प्रत्ययः भवति तस्य अ इति अवशिष्यते तत्र तद् अस्य अस्ति अथवा तद् अस्मिन् अस्ति इत्येतस्मिन् अर्थे मतुप् इति प्रत्ययः भवति तदस्यास्त्यस्मिन् इति मतुप् पूर्वं तत्र प्रसङ्गे इदं सूत्रम् अस्माभिः श्रुतं विस्तरेण तु तद्धितेषु पठिष्यते समीचीनम् भक्तिः अस्य अस्ति इति भक्तः मत्वर्थीयः अर्ष आद्य च अच् प्रत्ययः अत्र वर्तते मत्वर्थीयः भक्ति अ नाम भक्तिशब्दात् अच् एषः प्रत्ययः भवति भक्ति अच् अच् इत्येतस्य अ इति अवशिष्यते भक्ति अ तदनन्तरं भक्ति इत्यत्र यः इकारः वर्तते तस्य लोपः भवति भक्त अ भक्ता सुप्रत्ययः सस्य ऋत्विसर्गे सति भक्तः इति रूपं सिद्धं भवति एवं खलु कथयति मत्वर्थीयः अर्ष आद्य च अयम् अग्रे कथयति विषयतासम्बन्धः प्रत्यादिद्योत्यः द्वितीयार्थः इति नाम विषयतासम्बन्धः अत्र प्रत्यादिद्योत्यः भवति नाम प्रत्यादिभिः त्रिभिः विषयतासम्बन्धः द्योत्यते यः सः एव अत्र विधीयमानायाः द्वितीयायाः अर्थो भवति कर्मप्रवचनीये द्वितीयः इत्यनेन खलु द्वितीया विधीयते अतः तस्याः द्वितीयायाः अर्थः भवति तस्य अग्रे कथयति तस्य भक्तौ एकदेशे अन्वयः इति कस्य द्वितीयार्थस्य द्वितीयार्थः कः विषयतासम्बन्धः प्रत्यादिद्योत्यः द्वितीयार्थः कथयति विष्णुविषयकभक्तिमान् इत्यर्थः वस्तुतः अर्थः कः वर्तते विष्णुविषयकभक्तिमान् इति अर्थः वर्तते कथयति अत्र भक्तः भक्तिरूपं प्रकारविशेषं प्राप्तत्वात् इत्थं भूतः पूर्वमपि यल्लक्षणमुक्तं तल्लक्षणमपि स्मरन्तु अत्र च तस्य सङ्गतिं कर्तुं यत्नं कुर्वन्तु एवं किल पूर्वमुक्तं खलु अयं प्रकारः इत्थं तं प्राप्तः इत्थं भूतः एवं खलु तस्य आख्यानम् इत्थं तस्य आख्यानम् उपपादकम् इत्थं भूताख्यानम् अत्र उच्यते अत्र भक्तः भक्तिरूपं नाम अत्र उदाहरणस्य व्याख्याने अत्र भक्तः भक्तिरूपं प्रकारविशेषं प्राप्तत्वात् इत्थं भूतः नाम भक्तः इत्थं भूतः वर्तते यतोहि प्रकारविशेषं सः प्राप्तः वर्तते प्रकारविशेषः च कः भक्तिरूपः कथयति तस्य विष्णुविषयकतया उपपाद्यत्वात् विष्णुविषयः वर्तते तस्य इति कृत्वा विष्णुविषयकतया उपपाद्यत्वात् विषयतासम्बन्धः तदुपपादकः प्रतिद्योत्यः इति ज्ञेयम् अथवा प्रत्यादिद्योत्यः इति वा ज्ञेयम् इति नाम इत्थं भूताख्यान
विषयः अत्र नाम इत्थं भूतस्य आख्यानं वर्तते। इत्थं भूतः अत्र भक्तः वर्तते, नाम एवं प्रकारकः भक्तः वर्तते इति भावः। अतः तस्य आख्याने गम्यमाने, सामान्येन कथयामि चेत् तस्य कथने गम्यमाने प्रकृते प्रति परि अनु इत्येतेषां तत्र कर्मप्रवचनीयसंज्ञा भवति। अतः कर्मप्रवचनीययुक्ते द्वितीया विभक्तिः भवति। अतः विष्णुम् इत्येवं द्वितीयान्तः प्रयोगः तत्र श्रूयते। भक्तो विष्णुं प्रतिपरि अनुवा इत्येवं रीत्या। समीचीनं। ततः भाग इति मूले उक्तं खलु भागे इति। एतत् सम्बद्धम् उदाहरणम् अधुना वयं पश्यामः किल। तत्र भागे भागार्थः पूर्वं पठितः खलु, तत् स्मर्तव्यमादौ। कः अर्थः पठितः इति चेत् भागः स्वीकार्यांशः तत्स्वामी विवक्षितः, नाम तस्य स्वीकार्यांशस्य स्वामी अत्र भागशब्देन विवक्ष्यते इति भावः। उदाहरणं वक्ष्यते इति शेषः इति कथयति व्याख्याता। मूले उदाहरणमुक्तं खलु, लक्ष्मीर्हरिं प्रति परि अनुवा इति। लक्ष्मीः हरिं प्रतीति नाम स्वामित्वं द्वितीयार्थः इति। लक्ष्मीः हरिं प्रति परि अनुवा इति कथिति व्याख्याता। स्वामित्वं द्वितीयार्थः प्रत्यादिद्योत्यः, नाम प्रत्यादिभिः द्योत्यते स्वामित्वं प्रकृते। तदा हरेर्भाग इत्यर्थः, मूले पश्यन्तु, हरेर्भागः इत्यर्थः। यतोहि तत्र अर्थः उक्तः खलु, भाग इत्येतस्य कः अर्थः उक्तः, स्वीकार्यांशः तत्स्वामी विवक्षितः। स्वीकार्यांशः यः वर्तते तस्य स्वामी विवक्षितः भवति। तर्हि अत्रापि तदैव तथा तदर्थं पुरस्कृत्य एव सङ्गतिः कर्तव्या। हरेर्भागः इत्यर्थः। मूले उक्तं खलु, लक्ष्मीः हरिं प्रति परि अनुवा, नाम त्रीणि उदाहरणानि भवन्ति अत्रापि। लक्ष्मीः हरिं प्रति, लक्ष्मीः हरिं परि, लक्ष्मीः हरिम् अनु। यतोहि त्रयाणामपि प्रतिपर्यानूनां कर्मप्रवचनीयसंज्ञा भवति, अतः कृत्वा सम्यक् व्याख्याता कथयति। हरेः स्वभूतेति यावत्, नाम हरेः स्वकीया स्वभूता वर्तते लक्ष्मीः, अतः अत्र भागार्थः वर्तते। हरेः एव एकः भागः वर्तते इति भावः। विशिष्टया शैल्या भाव इति शब्दस्य कः अर्थः अत्र शक्यते कर्तुम् इति तत्र उक्तं वर्तते, तावदेव। समीचीनम् इति एतावान् कश्चन विशेषः अस्मिन् उदाहरणे भवति भागार्थे। अधुना कः अग्रिमः अर्थः इति सकृत् पश्यामः। वीप्सायामिति कथयति खलु अग्रे, उदाहरणं वक्ष्यते इति शेषः। वीप्सा इत्यस्य कः अर्थः पूर्वम् उक्तः चेत् व्याप्तुम् इच्छा वीप्सा वा, व्याप्तुम् इच्छायाः तत्र मूले नाम व्याख्यायाम् अर्थः उक्तः खलु, तदा वीप्सा इत्यस्य कः अर्थः उक्तः आसीत्, व्याप्तुम् इच्छा वीप्सा। सत्यं, व्याप्तुम् अर्थात् कार्त्स्येन सम्बन्धुम् इच्छा इति, एवं खलु। उदाहरणं वक्ष्यते इति शेषः। वृक्षं वृक्षं प्रति इत्यस्ति उदाहरणं। वृक्षं वृक्षं प्रति परि अनुवासिञ्चति इति उच्यते। वृक्षं वृक्षं प्रति परि अनुवा विद्योतते विद्युत् इत्यत्र तु लक्षणार्थः वर्तते। अत्र तु कार्त्स्न्यार्थः, नाम कार्त्स्येन अभिसम्बन्धुम् इच्छा वीप्सा भवति। कार्त्स्येन नाम व्याप्तुम् इच्छा वीप्सा इति भवति। वृक्षं वृक्षं प्रति इति व्याख्याता कथयति। नित्यवीप्सयोः इति द्विर्वचनं। तद्धितप्रकरणे नैव, तद्धितप्रकरणानन्तरं द्विरुक्तप्रकरणमेकं पठिष्यते।
तत्र इदं सूत्रम् अस्माभिः पठिष्यते नित्यवीप्सयोः इति। समीचीनम्। अतः किम् उक्तं, नित्यवीप्सयोः इति दुर्वचनं। कस्य दुर्वचनं? वृक्ष इत्येतस्य। अत्र सन्वाच्या इच्छा स्वरूपसति व्याप्तिरेव तु विवक्षिता। सन्वाच्या इच्छा नाम सन्प्रत्ययवाच्या भवति या इच्छा, धातोः कर्मणः समानकर्तृकात् इच्छायां वा इति सूत्रेण सन्निति प्रत्ययः भवति। अतः या इच्छा वर्तते सा सन्वाच्या वर्तते। अतः सन्वाच्या इच्छा स्वरूपसति व्याप्तिः एव विवक्षिता भवति। व्याप्तिरेव तु विवक्षिता। सा च कार्त्स्न्येन सम्बन्धात्मिका, नाम समग्रतया सम्बन्धात्मिका भवति। एवं खलु। आसां पङ्क्तीनां पूर्णतया स्पष्टता इतोपि उदाहरणस्य अर्थावगमनानन्तरं भविष्यति। कथयति, तथा च प्रकृत्यर्थगतकार्त्स्न्यम् एव व्याप्तिः, नाम प्रकृतिः या वर्तते, नाम द्वितीया यस्याः प्रकृतेः विधीयते। कस्याः प्रकृतेः द्वितीया विहिता वर्तते? वृक्ष इति प्रकृतेः द्वितीया विहिता वर्तते। तस्याश्च प्रकृतेः अथवा वृक्ष इत्येतस्य द्वित्वं च अत्र उच्यते नित्यवीप्सयोः इत्यनेन। कथयति, सा यद्यपि द्विर्वचनद्योत्या तथापि प्रतिपर्यनुयोगे तद्योत्यत्वमपि इति। द्विर्वचनेन यद्यपि द्योत्या भवति का व्याप्तिः, परन्तु प्रतिपरि अनुयोगे तद्योत्यत्वमपि, नाम प्रतिपरि अनु इत्येतेभ्यः अपि द्योत्यते का सा व्याप्तिः। तर्हि आहत्य कः अर्थः अत्र सम्पन्नः भवति इति चेत् तत्र उच्यते, तथा च कृत्स्नं वृक्षं सिञ्चति इत्यर्थः। नाम एकः उद्यानः वर्तते, एकम् उद्यानं वर्तते, तस्मिन् उद्याने 50 वृक्षाः वर्तन्ते। अतः सर्वम् अपि 50 वृक्षानपि सर्वानपि सिञ्चति इति। एवं खलु। तर्हि कार्त्स्न्यम् इह विवक्षितं, नाम वृक्षगता या व्यक्तिः वर्तते तस्याः कार्त्स्न्यं नाम सामग्र्यं, नाम सर्वेपि वृक्षाः अत्र विवक्षिताः वर्तन्ते इति भावः। कथयति, न तु अवयवकार्त्स्न्यम् इति नित्यवीप्सयोः इति भाष्ये स्पष्टं। नाम वृक्षस्य कञ्चन एकभागविशेषम् अवयवविशेषं सिञ्चति, अथवा एकः वृक्षः वर्तते तस्य सर्वान् अवयवान् सिञ्चति इति अर्थः न, परन्तु वृक्षगता व्यक्तिः या वर्तते, एवं खलु, सा च व्यक्तिः प्रतिवृक्षं भिद्यते। अतः सर्वाम् अपि व्यक्तिं, वृक्षव्यक्तिम् अथवा सर्वम् अपि वृक्षं सिञ्चति इति अर्थः अत्र विवक्षितः वर्तते इति भाष्यकारेण उक्तं वर्तते इति भावः। एवं खलु। तत्र प्रकृत उदाहरणे एव प्रतिसिञ्चति, वृक्षं प्रतिसिञ्चति इत्यत्र सिञ्चति इति प्रति एतदनन्तरं सिञ्चति इति क्रियापदमस्ति खलु, तस्य सकारस्य षत्वं भवेत्। केन? उपसर्गात् सुनोति, सुवति, स्यति, स्तौति, स्तोभति, स्थासेनय, सेदसि च सञ्जस्वञ्जाम् इत्यनेन। परन्तु प्रकृते तथा न भवति। सम्यक्। तद् पूर्वपक्षः अत्र उपस्थाप्यमानः वर्तते। कथयति, ननु सेचने वृक्षस्य कर्मत्वादेव द्वितीया सिद्धेः, नाम सेचनक्रिया या वर्तते तस्यां क्रियायाम् अत्र सत्याम् अथवा तस्याः क्रियायाः कर्मभूतः वृक्षः भवति। तस्य कर्मत्वादेव सिद्धे, कर्मत्वादेव द्वितीया सिद्धः भवति खलु, कर्मणि द्वितीया इत्यनेन द्वितीया उच्यते।
किमिह कर्मप्रवचनीयसंज्ञया इत्यतः आह। नाम तर्हि अत्र कर्मप्रवचनीयसंज्ञायाः प्रयोजनमेव किं वर्तते भो? किमर्थम् अत्र कर्मप्रवचनीयसंज्ञा कर्तव्या? कर्मप्रवचनीययुक्ते द्वितीया इति खलु उच्यते। अतः द्वितीया विभक्तिस्तु तावत् स्वतः एव सिद्धा खलु भवति। कर्मणि द्वितीया इत्यनेनैव खलु सिद्धः भवति। पुनः कर्मप्रवचनीयसंज्ञां विधाय पुनः द्वितीया विभक्तिः वक्तव्या इति का वा अपेक्षा? अतः आह अत्रेति मूले पश्यन्तु। अत्रोपसर्गत्वाभावान्नषत्वम् प्रति परि अनु इत्येतेषां कर्मप्रवचनीयसंज्ञा भवति खलु। तत्र पूर्वं च उक्तं किं यत् कर्मप्रवचनीयसंज्ञा गतिसंज्ञायाः उपसर्गसंज्ञायाः च अपवादसंज्ञा भवति इत्युक्तं खलु। अतः तदेव मूले उक्तं खलु अत्रोपसर्गत्वाभावान्नषत्वं व्याख्याता कथयति गत्युपसर्गसंज्ञापवादः कर्मप्रवचनीयसंज्ञा इत्युक्तम्। अतः अत्र प्रतेः कर्मप्रवचनीयसंज्ञया उपसर्गसंज्ञायाः बाधात् प्रति इत्यस्य कर्मप्रवचनीय अथवा परि अनु इति एतेषामपि इत्यनयोः अपि कर्मप्रवचनीयसंज्ञायाः उपसर्गसंज्ञया बाधः खलु भवति इति कृत्वा उपसर्गात् सुनोति इति षत्वं न भवति। इदं सूत्रम् अग्रे तिङन्तेषु पठिष्यते अस्माभिः। अतः उपसर्गात् सुनोति सुवति इत्यादिना सूत्रेण षत्वं न भवति इति। यत् कुतः? यदि उपसर्गः अपेक्षितः, प्रकृते तु उपसर्गः नास्ति खलु अयं कः प्रति वा परि वा अनु वा इति। उपसर्गः अयं नास्ति इति कृत्वा नाम अस्य कर्मप्रवचनीयसंज्ञया उपसर्गसंज्ञायाः बाधः कृतः अत्र इति कृत्वा उपसर्गत्वं प्रत्यादिनां नास्ति, उपसर्गत्वं प्रत्यादिनां नास्ति इति कृत्वा सिञ्चति इत्यस्य सकारस्य षत्वमपि न भवति। अग्रे कथयति व्याख्याता कर्मप्रवचनीयत्वाभावे तु नाम कर्मप्रवचनीयसंज्ञा अत्र यदि नोच्येत तर्हि तु प्रतेः उपसर्गत्वात् ततः परस्य सिञ्चतेः सस्य षत्वं स्यादित्यर्थः। नाम प्रति इत्येतस्य उपसर्गत्वात् ततः अनन्तरं विद्यमानः सिञ्चति इति क्रियापदं विद्यमानं यद् वर्तते तस्य सकारस्य षत्वं स्यात्, नाम षत्वं भवेत्। तथा चेत् तत्र वृक्षं वृक्षं प्रतिषिञ्चति, वृक्षं वृक्षं परिषिञ्चति, वृक्षं वृक्षम् अनुषिञ्चति। यतोहि तत्र उपसर्गे अपि इण् कारणीभूतः भवति षत्वार्थम्। इणकोः इति अधिकारबलात् आदेशप्रत्ययोः इत्यत्र अस्माभिः अयम् अधिकारः पठितः इणकोः। तदनन्तरं तत्रैव अपदान्तस्य मूर्धन्यः इत्यपि खलु पठितम्। अतः सम्यक्। अतः किमुक्तं प्रतेः उपसर्गत्वात् ततः परस्य सिञ्चतेः सस्य षत्वं स्यात्, सस्य सकारस्य षकारादेशः स्यात् इति अर्थः। ततः अग्रे उक्तं भाष्ये तु किमर्थमिदमुच्यते? एतावता ग्रन्थकर्तुः अभिप्रायः उक्तः, परन्तु भाष्ये वस्तुतः कथम् अत्र उच्यमानं वर्तते, नाम कः विचारः एतत् सम्बद्धः वर्तते इति कथयति। भाष्ये तु किमर्थमिदमुच्यते कर्मत्वादेव द्वितीया सिद्ध्यति उपसर्गसंज्ञानिवृत्तिस्तु न प्रयोजनम्। तत्र तु एवम् उक्तम् उपसर्गसंज्ञा निवृत्तिः तु अत्र प्रयोजनं न भवति। कुतः प्रयोजनं न भवति इति चेत् क्रियायोगाभावे तदा प्रसक्तेः इत्याक्षिप्य, नाम क्रियायोगः अत्र नास्ति। क्रियायोगाभावे तदप्रसक्तेः नाम प्रकृते उपसर्गसंज्ञायाः प्रवृत्तिरेव न भवति, प्रसक्तिरेव न भवति इत्याक्षिप्य, नाम एवम् आक्षेपं कृत्वा द्वितीयार्थम् एव एतत्
द्वितीयार्थम् एव एतत् कर्मप्रवचनीयसंज्ञाविधानम् इत्युक्तम्। द्वितीया विभक्त्यर्थमेव कर्मप्रवचनीयसंज्ञाविधानं कृतं वर्तते इति तत्र उक्तं। कथयति वृक्षस्य सेचने कर्मत्वे अपि तत् अविवक्षायां सम्बन्धविवक्षायां षष्ठीं बाधितुम् इदं कर्मप्रवचनीयत्वविधानं। नाम सम्बन्धविवक्षायां सत्यपि षष्ठीविभक्तिः यथा न स्यात्, सम्बन्धविवक्षां पुरस्कृत्य नाम वृक्षस्य सेचने तत्र वृक्षेण सह सम्बन्धविवक्षां कृत्वा सेचनप्रक्रियायाः सम्बन्धविवक्षां पुरस्कृत्य अपि सम्बन्धे षष्ठीविभक्तिः मा भूत्, परन्तु द्वितीयैव भवेत्, तदर्थं कर्मप्रवचनीयत्वविधानमत्र कृतं वर्तते इति भावः। सम्यक् कथयति। किञ्च वृक्षस्य सेचने कर्मत्वे अपि प्रथमतः प्रतिद्योत्यसम्बन्धे अन्वयेन अन्तरङ्गत्वात् तन्निमित्तषष्ठी बाधनार्थम् इदं। पश्यन्तु, वृक्षस्य सेचने कर्मत्वे अपि वृक्षस्य तत्र सेचने कर्मत्वे अपि नाम सेचनक्रियायां नाम सेचने वृक्षस्य कर्मत्वे अपि इति अन्वयः कर्तव्यः अत्र। नाम सेचनक्रियायां वृक्षस्य कर्मत्वे अपि प्रथमतः प्रतिद्योत्यसम्बन्धे नाम पूर्वं प्रति इत्यनेन द्योत्यते यः सम्बन्धः, सम्बन्धे अन्वयेन नाम सम्बन्धेन अन्तरङ्गत्वात् तन्निमित्तषष्ठी बाधनार्थमिदं। नाम सम्बन्धनिमित्ता षष्ठी या अत्र उत्पन्ना भवति तस्याः बाधनार्थम् इदं कर्मप्रवचनीयत्वम् अथवा कर्मप्रवचनीयत्वविधानं यद् वर्तते तस्य अपेक्षा भवति इति उच्यते। अग्रे कथयति वृक्षं वृक्षं प्रति पक्षिणः आसते इत्यादौ अकर्मकधातुयोगे अधिकरणादिसंज्ञानिरासार्थञ्च इदम् इति भाष्याशयः इति शब्देन्दुशेखरे मञ्जूषायां च स्पष्टम् इत्युच्यते। परन्तु तत्र भाष्ये उक्तं खलु क्रियायोगाभावे तदप्रसक्तेः इत्याक्षिप्य उक्तं खलु यतः भाष्यस्य पङ्क्तयः आरब्धाः ततः पश्यन्तु पुनः किमर्थमिदमुच्यते। कर्मत्वादेव द्वितीया सिद्ध्यति उपसर्गसंज्ञानिवृत्तिस्तु न प्रयोजनं क्रियायोगाभावे तदप्रसक्तेः। क्रियया योगः अत्र नास्ति। तर्हि सिञ्चति इति क्रियया सम्बन्धः नास्ति प्रति इत्येतस्य, अत एव क्रियायोगाभावः अत्र उच्यते इति भाष्यकर्तुः अभिप्रायः अत्र वर्तते। अतः भाष्यस्य प्रामाण्यानि आदाय शब्देन्दुशेखरे नागेशभट्टेन मञ्जूषायां च भट्टोजिदीक्षितस्य मतम् अत्र खण्डितं वर्तते इति भावः वर्तते। भवतु, अयं सर्वोपि उद्ग्रन्थस्थः विषयः वर्तते। दीक्षितस्तु एवम् अङ्गीकुर्वन् वर्तते अथवा एवं प्रतिपादयन् वर्तते यत् प्रकृते उपसर्गत्वं यथा न स्यात्, उपसर्गत्वे सति उपसर्गात् सनोति सुपति इत्यादिना प्रतिषिञ्चति इत्यादीनि षत्वयुक्तानि उदाहरणानि न लभ्येरन्, अतः उपसर्गत्वस्य बाधः यदि कृतः स्यात् तर्हि षत्वप्रवृत्तिरपि तत्र न स्यात्। अतः उपसर्गत्वबाधे सति षत्वबाधायां तत्र उपसर्गत्वस्य बाधे सति षत्वबाधायां षत्वाभावः अर्थात् षत्वं न भविष्यति। एवं खलु प्रतिसिञ्चति इत्येव तत्र प्रयोगः भविष्यति इति भावः। इतोपि विस्तरार्थं तु भाष्यमपि अत्रत्यं द्रष्टव्यं। शेखरे अपि समग्रं विवरणं, मञ्जूषायामपि सर्वं विवरणम् अत्र मृग्यम् अन्वेष्टव्यं, द्रष्टव्यं। दृष्ट्वा इतोपि विस्तरार्थं पठनीयं। परन्तु दीक्षिताभिप्रायः युक्त्यन्तरैः अत्र युक्तिभिः अत्र खण्डितः वर्तते नागेशेन इति तु विषयः स्पष्टः अत्र ज्ञायते। समीचीनम् इति। एवं तर्हि पीप्सार्थे अपि उदाहरणं दृष्टं। तत्र कथयति एषु किम् इति
व्याख्याता तत्र इङ्गितं करोति एषु किमिति कोऽर्थः प्रश्नस्य इति व्याख्यात्रा बोध्यते। किं बोध्यते? लक्षणेथं भूताख्यानभागवीप्सासु इति किमर्थमित्यर्थः, नाम इति कुतः उच्यते, किमर्थमुच्यते। अतः तत्र कथयति परिषिञ्चति इति। परिषिञ्चति इति कथयति अग्निम् इत्यादि शेषः अत्र कथयति। अत्र लक्षणाद्यभावात्, नाम लक्षणेथं भूतादयः अर्थाः उक्ताः चत्वारः, सः अर्थः अत्र नान्तर्भवति। लक्षणाद्यभावात् कर्मप्रवचनीयत्वाभावे, नाम कर्मप्रवचनीयत्वं न भवति इति कृत्वा उपसर्गात् सनोति सुपति इत्यादिना सूत्रेण इति कथयति। इति षत्वमिति भावः, नाम एतेन षत्वं भवति इति भावः इति अर्थः इति अत्र उच्यते। इदं च प्रत्युदाहरणम् अस्माभिः दृष्टम्। एवञ्च लक्षणेथं भूताख्यान इत्यादि सूत्रगतः विशेषः अपि अत्र सम्पन्नः भवति। उदग्रन्थेषु इतोपि विशेषान्तराणि भवन्ति, तानि तत्रैव द्रष्टुं शक्यन्ते। परन्तु अस्माभिस्तु तत्र कौमुदीग्रन्थस्य बालमनोरमाव्याख्याग्रन्थम् आदाय एव चिन्तनं सद्यः क्रियमाणं वर्तते इत्यपि च वयं जानीमः। समीचीनं। ततः इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति अभिरभागे इति। एवं खलु? अत्र अभिः इति प्रथमं पदं भवति, प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। अभागे इति च द्वितीयं पदं भवति, वा न वा? सप्तम्यन्तं पदं च तद् भवति। न भागः अभागः तस्मिन् अभागे इति भागार्थः पूर्वं पठितः खलु। तद्भिन्नार्थः अत्र ग्राह्यः। प्रकृते किं किम् अनुवर्तते इति चेत् कर्मप्रवचनीयाः इति अधिकारस्तु अस्ति एव। लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यणवः इति एतस्मात् सूत्रात् लक्षणेत्थं भूताख्यानवीप्सासु, नाम भागे इति नानुवर्तते, यतो हि तस्य निषेधः कृतः अत्र अभागे इति। अभागे इति वर्जं समग्रं सूत्रम् अनुवर्तते। ततः लक्षणादाविति व्याख्याता कथयति। लक्षणादाविति मूले पश्यन्तु। भागवर्जे लक्षणादौ अभिः उक्तसंज्ञः स्यात् इति। भागवर्जे नाम भागार्थं त्यक्त्वा ये अन्ये त्रयः अर्थाः पूर्वम् उक्ताः, तेषु अर्थेषु गम्यमानेषु अभि इत्यस्य कर्मप्रवचनीयसंज्ञा भवति। व्याख्याता कथयति आदिना इत्थं भूताख्यानवीप्सयोः सङ्ग्रहः इति भावः। तयोः अत्र ग्रहणं क्रियते इति भावः। एवं खलु? ततः अग्रे कथयति लक्षणे उदाहरति हरिम् अभिवर्तते इति। मूले पश्यन्तु। हरिम् अभिवर्तते। जयः क्व इति प्रश्ने इदमुत्तरं, नाम जयः क्व वर्तते, एवं खलु? अस्मिन् अस्य प्रश्नस्य उत्तरमिदमुच्यते। किं नाम हरिम् अभिवर्तते, नाम जयः हरिम् अभिवर्तते इति भावः। नाम हरिं प्रति वर्तते। तत्र उच्यते अग्रे लक्ष्यभावः अभिद्योत्यः द्वितीयार्थः। एवं खलु? अभिना द्योत्यते यः लक्ष्यभावः। लक्ष्यः कः? तत्र
हरिः खलु, नैव लक्ष्यः जयः खलु, लक्ष्यभूतः जयः, लक्षणभूतः हरिः, अतः तत्र द्वितीयो भवति। तदेव कथयति हरिलक्ष्यो जयः इत्यर्थः। हरिणा लक्ष्यते यः जयः सः अत्र, अतः प्रकृते हरिः लक्षणं भवति, जयः हरिलक्ष्यः भवति। अतः हरि इत्यस्य कर्मप्रवचनीयसंज्ञा भवति, कर्मप्रवचनीययुक्ते द्वितीया विभक्तिः च अत्र आयाति। हरिम् अभिवर्तते, नाम जयः हरिम् अभिवर्तते इति उच्यते। इति अग्रे कथयति भक्तो हरिम् अभि इति मूले उक्तं खलु, भक्तः हरिम् अभि इत्थं भूताख्याने इदमुदाहरणं भवति। कथयति विषयतासम्बन्धः अभिद्योत्यः द्वितीयार्थः। कः अर्थः अत्र फलति? कथयति हरिविषयकभक्तिमान् इत्यर्थः। अयं हरिविषयकः भक्तिमान् वर्तते, यथा पूर्वं दृष्टं खलु तद्वदेव अत्रापि गतसूत्रे यथा दृष्टं तद्वत्। अभि इति परिवर्तितः वर्तते शब्दः तावदेव, तत्र प्रतिपरि अनु एते आसन्, अत्र अभि इति परिवर्तितः वर्तते। भागार्थश्च एकः अत्र नास्ति, अन्ये त्रयः अर्थाः अत्र वर्तन्ते तावदेव। व्याख्याता कथयति वीप्सायाम् उदाहरति देवं देवम् अभिषिञ्चति। कथयति कार्त्स्न्यसम्बन्धात्मिका व्याप्तिः द्वितीयार्थः अभिधेयोत्या च। कोऽर्थः? कृत्स्नं देवम् अभिषिञ्चति इत्यर्थः इति। नाम प्रत्येकं देवः यः वर्तते तस्य स्नानं कारयति अथवा अभिषेकं कारयति इति भावः। एवं खलु। कथयति षत्वाभावादिपूर्ववत् इति, नाम षत्वस्य अभावादिकं सर्वं यत् पूर्वं चर्चितं तद् अत्रापि वक्तुं शक्यते इति भावः। एवं खलु। अग्रे कथयति मूले यदत्रेति, व्याख्याता इङ्गितं करोति यदत्रेति, मूले पश्यन्तु। अभागे किं नाम अभागप्रतिषेधः कुतः कृतः? कथयति यदत्र मम अभिष्यात् तद्दीयताम् इति। कोऽर्थः? अस्य उदाहरणस्य अर्थः अत्र कः अस्माभिः ग्राह्यः इति चेत् व्याख्यातारं पश्यन्तु। बहूनां द्रव्यं तण्डुलादि यत्र संसृष्टं तत्र इदं वाक्यं। बहूनां द्रव्यं, बहवः सन्ति, तेषां द्रव्यं तण्डुलादि यत्र संसृष्टं वर्तते, संयुक्तं वर्तते, तत्र इदं वाक्यम् उच्यते। किं? यदत्र मम अभिष्यात् तद्दीयताम्। कथयति स्वस्वामिभावः षष्ठ्यर्थः, मम इत्यत्र षष्ठी वर्तते खलु, अग्रे पठिष्यते सः सम्बन्धार्थः। कथयति अभिस्तद्योतकः, नाम तादृशषष्ठ्यर्थद्योतकः अभि वर्तते। अत्र संसृष्टद्रव्ये यद् वस्तु मम स्वभूतं स्यात् तन्मह्यं दीयताम् इत्यर्थः इति उदाहरणस्य अर्थो भवति। स्याद् इति अस्तेः लीरूपम्। अत्र मम भागः इत्यर्थतः पर्यवसानात् अभाग इति कर्मप्रवचनीयत्वपरिदासात् उपसर्गत्वस्य निर्बाधत्वात् उपसर्गप्रादुर्भ्यामस्तिर्यच्परः इति षत्वम्, एतेन षत्वं भवति। अभि स्यात्, स्यात् इति क्रियापदस्य सकारस्य षत्वं भवति। अर्थात् अत्र भागार्थः वर्तते, भागार्थे गम्यमाने प्रकृते अभि इत्येतस्य कर्मप्रवचनीयसंज्ञा न जाता, कर्मप्रवचनीयसंज्ञा नास्ति इति कृत्वा उपसर्गसंज्ञा अभि इत्येतस्य तिष्ठत्येव, उपसर्गसंज्ञा वर्तते इति कृत्वा अभि इत्येतस्मात् परतः स्यात् इत्येतस्य सकारस्य षत्वमपि भवत्येव। अतः अभिष्यात् इति रूपं तत्र भवति।
सम्यक्। ततः एतावत् पर्यन्तम् अत्र अस्य सूत्रस्य विषयः सम्पन्नः भवति। इदानीं तत्र अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं वर्तते अधिपरी अनर्थकौ इत्यस्ति। तत्र अधिपरी इति प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति। अनर्थकौ इति अपि प्रथमाविभक्तेः द्विवचनान्तं भवति। तत्र अधिश्च परिश्च अधिपरी इति इतरेतरयोगद्वन्द्वसमासः भवति। अविद्यमानः अर्थः ययोः तौ अनर्थकौ अथवा न विद्यते अर्थः ययोः तौ अनर्थकौ बहुव्रीहि समासो भवति। नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति अत्र बहुव्रीहि समासविधायकं वार्तिकम् अस्माभिः अग्रे पठिष्यते। समीचीनम्। ततः अग्रे उच्यते उक्तसंज्ञौ इति उच्यते। कर्मप्रवचनीयाः इति अधिकारः अस्ति खलु, अतः कथयति उक्तसंज्ञौ स्तः कौ अधिपरी, परन्तु कीदृशौ निरर्थकौ, नाम अनयोः यदा अर्थविशेषः न विवक्षितः भवति। कथयति कर्मप्रवचनीयसंज्ञकौ इत्यर्थः। नाम उक्तसंज्ञकौ नाम का संज्ञा अत्र उक्ता वर्तते इतः पूर्वम् इति चेत् कर्मप्रवचनीयसंज्ञा उक्ता वर्तते। यद्यपि ततः अपि पूर्वं तु बह्व्यः संज्ञाः उक्ताः वर्तन्ते, परन्तु कर्मप्रवचनीयसंज्ञा अत्र विवक्षिता वर्तते। सम्यक्। आम्, तत्र व्याख्याता उदाहरणं प्रति इङ्गितं करोति। कुतोऽध्यागच्छति, कुतः पर्यागच्छति इति मूले पश्यन्तु। कुतोऽध्यागच्छति, कुतः पर्यागच्छति, एवं खलु कथयति व्याख्याता। अत्र कुतः इति अपादानपञ्चम्यास्तसिल् अव्ययम् इदं भवति। किं शब्दात् तसिल् प्रत्ययः भवति, किम् इत्यस्य स्थाने कु इति आदेशः भवति। कुतः इति अव्ययं सिद्धं भवति। तद्धितेषु स्फुटीभविष्यति विस्तरेण। कथयति कस्मात् प्रदेशादागच्छति इत्यर्थः। कस्य उदाहरणस्य अर्थः कुतोऽध्यागच्छति, कुतः पर्यागच्छति। सम्यक्। अत्र अध्यागच्छति नाम कोऽर्थः, आगच्छति इत्येव अर्थः। कुतः पर्यागच्छति इत्यत्र पर्यागच्छति इत्यस्य कोऽर्थः, नाम आगच्छति इत्येव अर्थः। एवं खलु, आगच्छति इत्येव अर्थः। कुतः, यतोहि अत्र प्रयुक्तः यः अधि इति उपसर्गः कुतोऽध्यागच्छति इत्यत्र, पर्यागच्छति इत्यत्र च प्रयुक्तः परिति उपसर्गः, अयं निरर्थकः। अस्य यः कोऽपि अर्थः एव नास्ति, वा न वा? अस्य अर्थः न भवति। समीचीनम्। अतः कर्मप्रवचनीयसंज्ञा भवति, वा न वा? परन्तु कर्मप्रवचनीयसंज्ञायाः फलं किं, द्वितीया क्व श्रूयमाणा वर्तते। तदर्थमग्रे विवरणं पठनीयम्, आदौ व्याख्यायां ततः मूले च। पश्यन्तु किं कथयति। नन्वत्र अधिपर्योरनर्थकतया सम्बन्धस्य तद्योत्यत्वाभावेन द्योत्यसम्बन्धप्रतियोगित्व रूपकर्मप्रवचनीययुक्तत्वस्य अभावात् न द्वितीया प्रसक्तिः इत्यतः। नाम द्वितीया प्रसक्तिरेव अत्र नास्ति भोः इत्युच्यते। नाम कर्मप्रवचनीयत्वम् अस्ति, कर्मप्रवचनीयत्वस्य अभावः, नाम कर्मप्रवचनीयत्वस्य अत्र अभावः भवति इति प्रतिपाद्यते। कथं प्रतिपादितम्? अधिपर्योः अनर्थकः, नाम अनर्थकौ स्तः सम्बन्धस्य तद्योत्यत्वाभावेन, नाम सम्बन्धविशेषः यः वर्तते तस्य द्योत्यत्वम् आभ्याम् अधिपरिभ्यां न क्रियते। द्योत्यसम्बन्धप्रतियोगित्वरूप, नाम द्योत्यसम्बन्धप्रतियोगित्वरूपं यत् कर्मप्रवचनीय
त्वं भवति तादृशकर्मप्रवचनीययुक्तत्वस्य अभावः अत्र वर्तते इति कृत्वा न द्वितीया नाम द्वितीया प्रसक्तिरेव अत्र न भवति। अतः गतिसंज्ञा बाधात् मूले पश्यन्तु गतिसंज्ञा बाधात् गतिर्गतौ इति निघातो न इति व्याख्यात्रा या अवतरणिका उक्ता सा यदि नापि स्पष्टा तर्हि मूलस्य स्पष्टता तु सरलतया कर्तुं शक्यते नूनमेव नाम परि अनयोः गतिसंज्ञा कृता अनयोः कर्मप्रवचनीयसंज्ञा कृता खलु कर्मप्रवचनीयसंज्ञया गतिसंज्ञायाः बाधः जातः खलु। अतः मूले पश्यन्तु गतिसंज्ञाबाधः गतिर्गतौ इति निघातो न नाम अत्र गतिर्गतौ इत्यनेन सूत्रेण अनुदात्तत्वं प्राप्तं भवति तन्न अत्र भवति। यतोहि अनुदात्तत्वम् अत्र नापेक्षितं। किमुच्यते गतिर्गतौ इत्यनेन तेन उच्यते गतिः गतौ परतः अनुदात्तो भवति इत्युच्यते। गतिसंज्ञकः यः भवति सः गतिसंज्ञकः गतौ परतः अधि इत्यस्य गतिसंज्ञा यदि स्यात् गतौ परतः गतिः परतः का वर्तते आगच्छति इति काचित् गतिः वर्तते खलु। अतः अनुदात्तत्वं स्यात् गतिसंज्ञकस्य अनुदात्तत्वं स्यात् नाम प्रकृते अस्य अधि अपि च परि इत्यनयोः अनुदात्तत्वं स्यात् वा न वा। अनुदात्तत्वे सति नाम अनुदात्तत्वमत्र नापेक्षितम् अनिष्टं तत् अनुदात्तराहित्यमेव अत्र इष्टं वर्तते। यदि गतिसंज्ञा एव न स्यात् तर्हि अनुदात्तत्वमपि न स्यात्। तर्हि किं कर्तव्यं गतिसंज्ञायाः वारणं कर्तव्यं। गतिसंज्ञायाः निवारणं कथं स्यात् इति चेत् कर्मप्रवचनीयसंज्ञा वक्तव्या। कर्मप्रवचनीयसंज्ञा अधिवर्येनर्थकौ इत्यनेन उच्यते। अतः अत्र निघातः न भवति नाम अनुदात्तत्वम् अधिपरि इत्यनयोः न भवति इति भावः। तद् व्याख्याता कथं कथयन्नस्ति इति पश्यामः। कथयति अत्र गतिर्गतौ इत्यत्र पदात् इत्यधिकारात् पदात् परत्वसम्पत्तये कुतः इत्युपात्तमिति भावः। नाम तत्र पदात् इति अपेक्षितं नाम पदात् परतः गतिसंज्ञकः अपेक्षितः ततः परतः गतिः काचित् अपेक्षिता तद् गत्यर्थकः धातुः वा गत्यर्थापन्ना काचित् क्रिया वा अपेक्षिता तदा गतिसंज्ञकस्य उदात्तत्वम् अनुदात्तत्वं भवति। अतः सर्वाणि निमित्तानि अत्र लब्धानि स्युः एतदर्थं कुतः इति अव्ययं तत्र उपात्तं पूर्वपदत्वेन। कथयति अत्र प्रभवति पराभवति अनुभवति इत्यादौ प्रादेः इव नाम प्रभवति इत्यत्र पराभवति इत्यत्र परा अनुभवति इत्यत्र अनु आदिशब्देन एते सर्वेपि तत्र परा अनु इत्येतौ अपि ग्राह्यौ। कथयति प्रादेः इव अर्थान्तरद्योतकत्वाभावे अपि अर्थान्तरस्य द्योतकत्वं न भवति इति कृत्वा अपि धात्वर्थद्योतकत्वम् अस्त्येव नाम धात्वर्थद्योतकत्वं तु भवत्येव। अर्थान्तरद्योतकत्वाभावेन अनर्थकत्वव्यवहारः इति नाम अर्थान्तरः एव यदि न लभ्यते तर्हि अनर्थकत्वं तस्य उपसर्गस्य भवति इति भावः। कथयति उक्तं च भाष्ये अनर्थान्तरवाचिनौ धातुना उक्तक्रियायाम् एव अहतुः इति न स्यात् अहेतुः इति स्यात्। अहेतुः इति स्यात् इति पाठभेदः सकृत् द्रष्टव्यः अथवा भाष्यमेव अत्र द्रष्टव्यम्। अनर्थान्तरवाचिनौ धातुना उक्तक्रियायाम् एव तत्र वस्तुतः आहतुः इति लिटः प्रयोगः यथा अतुसि द्विवचने लिटः प्रयोगः भवति खलु वाचिनौ इत्यभियुक्तं आहतुः इति अत्र विवक्षा का वर्तते इत्यर्थं भाष्यस्य एव पौर्वापर्यं द्रष्टव्यं स्यात्।
अस्तु, एतदादाय पुनः उक्तं च भाष्ये इत्यतः आदाय पुनः एकवारं चर्चाम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे षोडशः एषः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।